पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये सुरङ्द्वाङ्गवारिं महादेवमेकं स्मरामि स्मरारिम् महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूतङ्गभूषं विरूपाक्षमिन्द्वर्कवाहिं त्रिनेत्रं सदानन्दमीडे प्रभुपञ्चवक्त्रं गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानीकलत्रं भजे पञ्चवक्त्रम् शिवाकान्तशम्भो शशाङ्कार्धमूले महेशानशूलिन् जटाजूटधारिन् त्वमेको जगद्व्यापको विश्वरूपः प्रसीद प्रसीद प्रभो पूर्णरूप परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकार ओङ्कारवेदं यतो जायते पाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वं न भूमिर्न चापो न वह्निर्न वायु नाकाशमास्ते न तन्द्रा न निन्द्रा न चोषणं न शीतं न देशो न वेशो न यस्यास्ति मूर्तिस्मूर्तिमूर्तिं तमीडे अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमपारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनं नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य प्रभो शूलपाणे विभो विश्वनाथ महादेव शम्भो महेश त्रिनेत्र शिवाकान्त शान्त स्मरारे पुरारे त्वदन्यो वरन्यो न मान्यो न गण्या शम्भो महेश करुणामय शूलपाणे गौरीपते पशुपते पशुपाश नाशिं काशीपते करुणया जगदेकस्त्वं हसि पासि विद्यासि महेश्वरोऽसि ततो जगद्भवति देवभवस्मरारे त्वयैव तिष्ठति जगन्मृणविश्वनाथ त्वयैव गच्छति लयं जगदेतदीश लिङ्गयात्मकं हरचराचरविश्वरूपिणम्